गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत अध्याय 24 स्कंध 5। श्री शुक उवाच। अधस्तात् सवितुर्योजनायुते स्वर्भानुनक्षत्रवज्रतीत्येके योषावमरत्वं ग्रहत्वं चालभत भगवद अनुकंपया स्वयं सुरापशदः सैङ्घिकयो ह्यतदर्हस्तस्य तात जन्म कर्माणि चोपरिष्टाद् वक्ष्यामः। यदस्तरेण मण्डलं प्रतपतस्तद्विस्तरतो योजनायुतमाचक्षते द्वादशसहस्रं सोमस्य 13,000 राहुर्यः पर्वणि तद्व्यवधान कृद्वैरानुबन्धः सूर्याचन्द्रं सावभिधावते तन्निशम्योभयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दैतमस्त्रं तत्तेजसा दुर्विशहं मुहुः परिवर्तमानमभ्यवस्थितो मुहूर्तम् उद्विजमानश्चकितहृदय आरादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। तदोधस्तात् सिद्धचारण विद्याधराणां सदनानि तावन्मात्र एव ततोधस्ताध्यक्षरक्षः पिशाचप्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद्वायुः प्रवाति यावन्मेधा उपलभ्यते ततोधस्ताधच्छत योजनान्तर इयं पृथिवी यावद्धंसभासस्येन सुपर्णादयः पवित्रत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमेर्यथा सन्निवेशावस्थानमवनरेप्यधस्तात् सप्तभुविवरा एकैकशो योजनायुतान्तरेणायां विस्तारेणोपक्लृप्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालम् इति। एतेषु हि विलस्वर्गेषु स्वर्गादप्यधिककामभोगैश्वर्यानन्दभूतिभिः सुसमृद्धभवनोद्यानाक्रीडविहारेषु दैत्यदानवकाद्रवेया नित्यप्रमुदितानुरक्त कलत्रापत्यबन्धुसुहृद अनुचरा गृहपतय ईश्वरादप्यप्रतिहतकामा मायाविनोदा निवसन्ति। येषु महाराजमयेन मायाविना विनिर्मिता पुरो नानामणिप्रवरप्रवेकविरचितविचित्रभवन प्राकारगोपुरसभा चैत्यचत्वारायतन आदिभिः नागासुरमिथुनपारावत सुखसारिकाकीर्ण कृत्रिमभूमिभिर्विवरेश्वरग्रहोत्तमैः समलङ्कृताश्चकाशिति। उद्यानानि चातितरां मनयेन्द्रियानन्दिभिः कुसुमफलस्तवकसुभगकिसलया वनतरुचिरविटपविटपिनां लताङ्गालिङ्गितानां श्रीभिः सम्मिथुनविविधविहङ्गं जलाशयानां मलजलपूर्णानां झषकुलोल्लङ्घन क्षुभितनीरजकुमुदकुवलय कल्हारनीलोत्पल्लोहितशतपत्रादि वनेषु कृतनिकेतनानामेक विहाराकुलमधुरविविधश्वानादिभिरिन्द्रियोत्सवैरमरलोकश्रियम् अतिशयितानि। यत्र हा भावनं भयमहोरात्रादिभिः कालविभागैरुपलक्ष्यते यत्र हि महाहि प्रवरशिरोमणयः सर्वं तमः प्रबाधन्ते न वा एतेषु वसतां दिव्यौषधिरस्य रसाय
अन्नपान स्नानादिभिः राधयो व्याधयो बलिपलितजरादयश्च देहवैवर्ण्य दौर्गन्ध्यश्वेदक्लमग्लानिरिति वयोवस्थाश्च भवन्ति न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजश्चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव श्रवन्ति पतन्ति च अथातले मयपुत्रो असुरो बलो निवसति येन हा वा इह सृष्टाः षण्बतिर्मायाः काश्चनाद्यापि मायाविनो धारयन्ति यस्य च जृम्भमाणस्य मुखतस्त्रयः स्त्रीगणा उत्पद्यन्त स्वैरिण्यः कामिन्यः पुंश्चल्य इति वा इति या वै विलायनं प्रविष्टं पुरुषं रसेन हाटकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मितसंलापोपगोहनादिभिः स्वैरं किल रमयन्ति यस्मिन् उपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहम् इत्युत महागज बलम् आत्मानम् अभिमन्यमानः कथ्यते मदान्ध इव ततोधस्ताद्वितलो हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापतिसर्गोपब्रह्मणाय भवो भवान्यासः मिथुनीभूत आस्ते यतः प्रवृत्ता सरित्प्रवरा हाटकीनां भवयोर्वीर्येण यत्र चित्रभानुर्मातरिश्वना समिध्यमान् ओजसा पिबति तन्निष्ठैयुतं हाटकाख्यं सुवर्णं भूषणेनाशुरेन्द्रावरोधेषु पुरुषाः सह पुरुषीभिर्धारयन्ति ततोधस्तात् सुतले उदारश्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेनादितेर्लब्धकायो भूत्वा बटुवामनरूपेण पराक्षिप्तलोकत्रयो भगवदनुकम्प्यैव पुनः प्रवेशित इन्द्रादिषु विद्यामानया सुसमृद्धया श्रिया विजुष्टः स्वधर्मेणाराधयस्तमेव भगवन्तम् आराधनीयम् अपगतसाध्वश आस्ते धुनापि नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तद्भगवत्यशेषजीवनिकायानां जीवभूतात्मभूते परात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादरसमाहितमनसा सम्प्रतिपादितस्य साक्षादपवर्गद्वारस्य यद्विलनिलयैश्वर्यं राजन् सम्पूर्णजीव यस्य हावावच्छुतपतनप्रस्खलनादिषु विवशः शक्रन्नामाभिगृणन् पुरुषः कर्मबन्धनमञ्जसा विधुनोति यस्य हैव प्रतिपादनं मुमुक्षुवोऽन्यथैव उपलभन्ते तद्भक्तानामात्मवतां सर्वेषाम् आत्मन्यात्मद आत्मत अयैव अतएव न वै भगवान् नूनम् अमुष्यानुजग्राह यदुत पुनरात्मानुस्मृतिमोषणं मायामय भोगैश्वर्यमेवातनुतेति यत्तद् भगवतान् अधिगतान्योपायेन याञ्छाच्छलेनापहरत् स्वशरीरावशेषितलोकत्रयो वरुणपाशैश्च सम्प्रति मुक्तो गिरिदर्यां चापवित्त इति होवाच नूनं बतायं भगवानर्थेषु न निष्णातो यो साविन्द्रो यस्य सचिवो मन्त्राय व्रत एकान्ततो बृहस्पतिस्तमतिहाय स्वयम् उपेन्द्रेण आत्मानम् अयाच्युतात्मनं मनश्चाशिषु नो एव तद्दास्यमतिगम्भीरवयसः कालस्य मनवन्तर्परिवृत्तं कियल्लोकत्रयमिदम् यस्यानुदास्यमेवास्मद्
पितामहः किल बभ्रे न तु स्वपित्र्यं यदुता कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपथं मृजितकषायः को वाश्मद्विधः परिहीण भगवद् अनुग्रह उपजिग मिश्रतीति तस्यानुचरितम् उपरिष्टाद् विस्तरिष्यते यस्य भगवान् स्वयं अखिल जगद्गुरुर्नारायणो द्वारि गदापाणिर्वतिष्ठते निजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पदादस्कन्धरो योजनायुतायुतं दिग्विजय उच्चाटितः ततोधस्तात् तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्धस्वपुरत्रयस्तत्प्रसादाल्लब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयते ततोधस्तान्महातले काद्रवेयाणां सर्पाणां नैकशीर्षां क्रोधवशोनां गणः कुहकतक्षककालीयशुषेणाधिप्रधाना महाभोगवन्तः पतत्रिराजाधिपतेः पुरुषवाहादन्वरतम् द्विजमानाः स्वकलत्रापत्यसुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति तदोधस्ताद्रशातले दैतेया दानवाहणपडयो नाम निवातकवचा कालेया हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्या महौजसो महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहतबलाविलेपा विलेशया एव वसन्ति ये वै शरमयेन्द्रदूत्या बागभिर्मन्त्रवर्णाभिरिन्द्रादि बिभ्यति ततोधस्तात् पाताले नागलोकपतयो वासुकिप्रमुखाः शङ्खकुलिक महाशङ्खश्वेत धनञ्जयधृत राष्ट्रशङ्खचूर्ण अश्वतर देवदत्तादयो महाभोगिनो महामर्षा निवसन्ति येषामुहा वै पञ्चसप्तदशशतसहस्रशीर्षाणां फणासु विरचिता महामणयो रुचिष्णवः पातालविवृतिमिरनिकरं स्वरुचिषा विधमन्ति बोलो वृंदावन बिहारी लाल की जय। अथ पंचविंशो अध्यायः भूविवर्विद्युपवर्णनम्। श्रीशुक उवाच तस्य मूलदेशे त्रिंशद्योजनसहस्रान्तर आस्ते या वै कला भगवतस्तामसी समाख्याता अनन्त इति सात्वतीया दृष्टदृश्ययोः सङ्कर्षणम् अहमित्यभिमानलक्षणं ये सङ्कर्षणम् इत्याचक्षते यस्येदं चितिमण्डले भगवतोऽनन्तमूर्तेः सहस्रशिरस एकस्मिन्नेव शीर्षणि ध्रियमाणं सिद्धार्थ एव लक्ष्यते यस्य हावा इदं कालेनोपसञ्जिहीर्षितोमर्ष विरचितरुचिर्भ्रमद्भुवोरन्तरेण साङ्कर्षणो नाम रुद्र एकादशव्यूहस्त्रयक्ष अस्त्रिशिखं शूलमुत्तं भयन्नुत्तिष्ठत् युगलारुणविशदनखमणि सण्डमण्डलेष्वहि पतयः सहसात्वतर्ष भैरेकान्त भक्तियोगेनावनमन्तः स्ववदनानि परिस्फुरत कुण्डलप्रभामण्डितगण्डस्थलान्य अतिमनोहराणि प्रमुदितमनसः खलु विलोकयन्ति यस्यैभिः नागराजकुमार्य आशिष आशासानाश्च आर्वंग बलय विलसित विशद विपुल धवल सुभग रुचिर भुजरस तस्तंभेष्वगुरुचंदन अगुरुचंदन कुमकुम पंकानुलेपेनावलिम्पमानास्तद भीमर्शनोन्मथित
हृदये मकरध्वजावेश रुचिर्ललितस्मितास्तद अनुरागमदमुदित मदविघूर्णितारुणकरुणावलोक नयनवदनारविन्दं सव्रीडं किल विलोकयन्ति। स एव भगवान् अनन्तो अनन्तगुणार्णव आदिदेव उपसंहृतामर्षरोषवेगो लोकानां स्वस्तय आस्ते ध्यायमानः सुरासुरोरगसिद्धगन्धर्वविद्याधर मुनिगणैरनवरत मदमुदितविकृतबिह्वललोचनः सुललितमुखरिकामृतेनाप्यायमानः स्वपार्षद्विबुधयूथपतेन परिम्लानरागबतुलसिकामोदं ध्वाशवेन। ध्यायमानः सुरासुरोरगसिद्धगन्धर्वविद्याधरमुनिगणैरनवरतमदमुदितविकृतबिह्वललोचनः सुललितमुखरिकामृतेनाप्यायमानः स्वपार्षद्विबुधयूथपतेन परिम्लानरागबतुलसिकामोदं ध्वाशवेन। माद्यन्मधुकरत्रातमधुरगीतश्रियं वैजयन्तीं स्वां वनमालां नीलवासा एककुण्डलोहलककुदि कृतसुभगसुन्दरभुजो भगवान् माहेन्द्रो वारणेन्द्र एव काञ्चनीं कक्षामुदारलीलो बिभर्ति। य एष एव मनुश्रुतो ध्यायमानो मुमुक्षूणाम् अनादिकालकर्मवासनाग्रथितं विद्यामयं हृदयग्नधिं सत्त्वरजस्तमोमयम् अन्तर्हृदयं गत आशो निर्भिनत्ति। तस्यानुभावान् भगवान् स्वयंभुवो नारदः सहितं वरुणां सभायां ब्रह्मणः संश्लोकयामास। उत्पत्तिस्थितिलयहेतवोश्च कल्पाश्चत्वाद्याः प्रकृतिगुणाय दीक्षया यद्रूपं ध्रुवं कृतं यदेकम् आत्मनं नानाधात् कथमोह वेद तस्य मूर्तिं न पुरुकृपया बभार सत्वं संशुद्धं सदसदिदं विभाति यत्र यल्लीला मृगपतिराददेनवत्या मादातुं स्वजनमनाश्युतारवीर्यः यन्नाम श्रुतमनुकीर्तयेदकस्मादार्तो वा यदि पतितः प्रलम्भनाद्वा हन्यन्त्यम् अह सपदि नृणां शेषमन्यं कं शेषाद् भगवत् आश्रयेण मुमुक्षुः मूर्धन्यर्पितमणुवत्सहस्रमूर्धो भूगोलं सगिरिसरित्समुद्रसत्त्वम् आनन्त्य आदिनिमित्तविक्रमस्य भूम्नः को वीर्याण्यधिगणयेत् सहस्रजिह्वः। एवं प्रभावो भगवानन्तो दुरन्तवीर्योरुगुणानुभावः मूले रसायाः स्थित आत्मतन्त्रो यो लीलया क्ष्मां स्थितये बिभर्ति। एता ह्येवेन्द्रभिरुपगन्तव्या गतयो यथा कर्म विनिर्मिता यथोपदेशमनुवर्णिताः कामान् कामायमानैः एतावतीर्हि राजन् पुंसः प्रवृत्तिलक्षणस्य धर्मस्य विपाकगतय उच्चावचा विसदृशा यथा प्रन्नं वचा व्याचख्ये किमन्यत् कथयाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमे स्कन्धे भूविवरविद्युपवर्णनं नाम पंचविंशोऽध्यायः। हरि ओम तत्सत्। बोलो श्री कृष्ण अर्पणम् अस्तु। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।